रासमण्डलमध्यस्थं रासोल्लाससमुत्सुतं रत्नसिंहासनस्थं च रत्नभूषणभूषितं रासेश्वरं रासकरं वरं रासेश्वरीश्वरं रासाधिष्ठातृदेवं च वन्दे रासविनोदिनं रासायासपरिश्रान्तं रासरासविहारिणं रासोत्सुकानां गोपीनां कान्तं शान्तं मनोहरं प्रणम्य चत्तम् इत्युक्त्वा प्रहस्त्य वदना सती उवास सा सकामा च रत्नसिंहासने वरे। इति वाणीकृतं स्तोत्रं प्रातः उत्थाय यः पठेत् बुद्धिमान् धनवान् सोऽपि विद्यवान् पुत्रवान् सदा।